नमस्सर्वेभ्यः। अद्य किञ्चित् विलम्बः जातः, क्षम्यताम्। अद्य वैशेषिकशास्त्रपरिचयं कुर्मः। वैशेषिकदर्शनस्य काणाददर्शनम्, औलूक्यदर्शनम् इति च नामान्तराणि वर्तन्ते। यतः वैशेषिकसूत्राणां रचना कणादः उत उलूकः कृतवान्। कणादस्य अपरनाम वर्तते उलूकः। अपरनाम इत्युक्ते तस्य वंशीयनाम वर्तते उलूकः। अतएव काणाददर्शनम्, औलूक्यदर्शनम् इति वैशेषिकदर्शनस्य नामान्तराणि वर्तन्ते। तदनन्तरं प्रशस्तपादाचार्यः पदार्थधर्मसङ्ग्रहम् इति प्रशस्तपादभाष्यं च रचितवान्। व्योमशिवाचार्यः व्योमवती रचितवान्। उदयनाचार्यः किरणावलीं रचितवान्। श्रीधराचार्यः न्यायकन्दली, श्रीवत्साचार्यः न्यायलीलावती, अभिनवगुप्तः परात्रिंशिकावृत्तिः, शङ्करमिश्रः कणादरहस्यं, पद्मनाभमिश्रः सेतुः, जगदीशतर्कालङ्कारः सूक्तिः च लिखितवन्तः। वैशेषिकसूत्राणाम् अध्यायानां परिचयं कुर्मः। प्रथमे अध्याये षण्णां पदार्थानां कथनं, जातिविशेषयोर्निरूपणं च कृतम्। द्रव्यप्रतिपादके द्वितीय अध्याये भूतविशेषलक्षणं, दिक्कालयोः प्रतिपादनं च कृतम्। आत्मान्तःकरणयोः लक्षणं तृतीय अध्यायस्य विषयः। चतुर्थ अध्यायस्य विषयः तु शरीरोपयोगि विवेचनं, शरीरविवेचनं च भवति। शरीरसम्बन्धि कर्मत्वचिन्तनं, मानसकर्मचिन्तनं च पञ्चम अध्याये प्रतिपादितं भवति। षष्ठे तु दानप्रतिग्रहधर्मविवेकः, चातुराश्रमोचितधर्मनिरूपणं च कृतं दृश्यते। बुद्धिनिरपेक्षगुणप्रतिपादनं, तत्सापेक्षगुणप्रतिपादनं, समवायप्रतिपादनं च सप्तम अध्यायस्य विषयः। निर्विकल्पक सविकल्पक प्रत्यक्षप्रमाणचिन्तनम् अष्टम अध्याये, बुद्धिविशेषप्रतिपादनं नवमे अध्याये, अनुमानभेदप्रतिपादनं दशमे अर्थात् अन्तिमे अध्याये च निरूपितम्। एवं चेत् वैशेषिक सूत्रग्रन्थे 10 अध्यायाः सन्ति। न्यायशास्त्रे 16 पदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः भवति। प्राचीनन्यायशास्त्रे गौतमसूत्रम् एवमस्ति। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क निर्णय वाद जल्प विदण्डा हेत्वाभास छल जाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। अन्नंभट्टस्य तर्कसंग्रहानुसारेण अर्थात् नव्यन्यायानुसारेण पदार्थनामानि सन्ति।
द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति। किन्तु कणादस्य अनुसारेण अभावः पदार्थः नास्ति, षट् भावपदार्थाः एव सन्ति। अन्ये वैशेषिकानां ग्रन्थेषु कीदृशमस्ति इति पश्यामः। प्रशस्तपादभाष्ये इत्थमस्ति: द्रव्यगुणकर्मसामान्यविशेषसमवायानां षण्णां पदार्थानां साधर्म्यवैधर्म्यतत्त्वज्ञानं निःश्रेयसहेतुः तच्च ईश्वरः चोदनाभिव्यक्तात् धर्मादेव इति। सप्तपदार्थी नाम ग्रन्थे शिवादित्यः एव सप्तपदार्थानां निरूपणं कृतवान्। द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति। शिवादित्यः सप्तपदार्थी नाम ग्रन्थे लिखितवान्। वैशेषिकाणां मते नवद्रव्याणि सन्ति। तत्तु अस्माकं तर्कसङ्ग्रहानुसारेण एव। तत्र द्रव्याणि पृथिव्यप्तेजो वायु आकाश काल दिक् आत्म मनांसि सामान्यविशेषसंज्ञयोक्तानि नवेव इति। पृथिवी अप् तेजः वायुः आकाशं काल दिक् कालः दिक् आत्मा मनः चेति। तत्र मूर्तद्रव्याणि पृथिव्यप्तेजो वायुमनसां परत्वापरत्ववत्वं मूर्तत्वं वेगवत्वं कर्मवत्वं च साधर्म्यम् इति न्यायसिद्धान्तमुक्तावल्याम् उक्तं वर्तते। अर्थात् मूर्तद्रव्याणि कानि? पृथिवी अप् तेजः वायुः मनश्च। अमूर्तद्रव्याणि कानि? आकाशं कालः दिक् आत्मा चेति। वैशेषिकाणां कृते गुणाः 24, तदपि तर्कसङ्ग्रहानुसारेण एव। गुणाश्च रूप रस गन्ध स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व बुद्धि सुख दुःख इच्छा द्वेष प्रयत्नाः चेति कण्ठोक्ताः 17। आदौ वैशेषिकदर्शने 17 गुणाः एव आसन्। तत्र प्रयत्नाः च इति चकार च शब्द समुच्चिताश्च गुरुत्व द्रवत्व स्नेह संस्कार अदृष्ट शब्दाः 7 एव। तत्र अदृष्ट इत्युक्ते धर्माधर्म इत्येवं 24 गुणाः इति प्रशस्तपादभाष्ये उक्तं वर्तते। वैशेषिकानां कर्माणि उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानि 5 एव कर्माणि। वैशेषिकानां सामान्यं द्विविधं परं सामान्यम् अपरं सामान्यं च। वैशेषिकानां विशेषः नित्यद्रव्यवृत्तयः अन्त्याविशेषाः ते खलु अत्यन्तव्यावृत्तिहेतुत्वात् विशेषा एव। वैशेषिकानां समवायः आयुधसिद्धानाम् आधारभूतानां
यः सम्बन्धः इह प्रत्ययहेतुः सः समवायः इति। वैशेषिकानाम् अभावः तत्तु नव्यन्यायानुसारेण प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावः चेति। तत्र वैशेषिकदर्शने बुद्धिः का इति पश्यामः। बुद्धिरुपलब्धिज्ञानं प्रत्ययः इति पर्यायः। सा च अनेकप्रकार अर्थानन्द्या प्रत्यर्थनियतत्वात् तस्याः सत्यप्यनेकविधत्वे समासतो द्विविधे विद्या च अविद्या च इति। तत्र अविद्या चतुर्विधा संशय विपर्यय अनध्यवसाय स्वप्नलक्षणाश्चेति। एतदपि प्रशस्तपादभाष्ये बुद्धिप्रकरणे उक्तमस्ति। तत्र प्रत्यक्षप्रकरणे अर्थात् प्रशस्तपादभाष्ये प्रत्यक्षप्रकरणे इत्थमुच्यते। विद्यापि चतुर्विधा प्रत्यक्षं लैङ्गिकं स्मृति आर्षं चेति। तर्हि वैशेषिकदर्शनानुसारेण चतुर्विधा विद्या आसीत्। प्रत्यक्षं लैङ्गिकं स्मृति आर्षं चेति। एवं वैशेषिकदर्शनस्य सामान्यपरिचयः जातः। धन्यवादः।